विनियोक्ष्यमाणसंस्कारोऽप्यनेकविधः यस्य विनियोगः इतः परं भविष्यति उपयोगः यस्य पदार्थस्य उपयोगः अनन्तरमेव भविष्यति तस्य कृते कश्चन संस्कारः क्रियते सोऽप्यनेकविधः कथं साक्षाद्विनियुक्तसंस्कारः साक्षाद्विनियुक्तस्य यदुपकारकं तत्संस्कारः विनियोक्ष्यमाणसंस्कारः इति सामान्यतः उदाहरणानि आगच्छन्ति पश्यतु कस्मिन् पृष्ठे अस्ति उपयोक्ष्यमाणसंस्कारः तदेव तत्र आद्यः यथा व्रीहीन् अवहन्ति इत्यादिः पश्यतु व्रीह्युद्देशेन किं विधीयते अवहननं विधीयते अवहननं नाम उलूखलमुसलाभ्यां व्रीहीणां ताडनं तुषविमोकार्थम् अस्माभिः बहुवारम् इदं चिन्तितं तत्र साक्षात् व्रीहिभिर्यजेत इति विनियोगः व्रीहीणां यागाङ्गतया जातः पुनः वदामि यागस्य अङ्गतया व्रीहीणाम् उपयोगः यागाङ्गतया व्रीहीणां विधानम् अस्ति व्रीहिभिर्यजेत इति दर्शपूर्णमासप्रकरणे वचनं वर्तते तर्हि साक्षात् व्रीहीणां विनियोगः अस्ति साक्षात् विनियुक्तस्य व्रीह्याख्यस्य द्रव्यस्य उपयोगः तु न जातः उपयोगः कदा भवति पुरोडाशरूपेण व्रीहीणाम् उपयोगः भविष्यति इतः परम् एतावत्पर्यन्तं न जातं तदानीं कश्चन संस्कारः विधीयते व्रीहीन् अवहन्ति इति साक्षात् विनियुक्तस्य आद्यः व्रीहीन् अवहन्ति इत्यादिः पश्यतु व्रीहिभिर्यजेत इत्यादिवाक्यविहित इत्यादिवाक्यविनियुक्त व्रीहीणाम् अवहननसंस्कारः एकम् उदाहरणं द्वितीयः यथा वत्समालभेत इति आलम्बनं नाम हस्तेन एवं स्पर्शनं तत्र दोहाङ्गत्वेन विनियुक्तस्य गोद्रव्यस्य उपकारकः यः वत्सः तत्संस्कारकम् इदम् आलम्बनम् अग्निहोत्रे 10 द्रव्याणि सन्ति अग्निहोत्रमिति किञ्चन कर्म तस्मिन् कर्मणि 10 द्रव्याणि विकल्पेन विहितानि पयसा जुहोति यवाग्वा जुहोति एवं दध्ना जुहोति बहु अस्ति तत्र पयसा अग्निहोत्रहोमः कर्तव्यः इति चिन्तयामः तदानीं अथवा दध्ना वा पयसा वा तत्र क्लेशो नास्ति तत्र गोदोहनं कर्तव्यं गोदोहनं नाम गोसकाशात् दुग्धं क्षीरं स्वीक्रियते तत् गोदोहनम् इति उच्यते तदर्थं साक्षात् गोद्रव्यं विहितं नाम पयस्वीकरणार्थं गौः इति द्रव्यं किञ्चित् विहितं तदर्थं गोः सकाशात् क्षीरं स्वीकर्तव्यं चेत् वत्सः अपेक्षितः वत्सः आदौ पयः पिबति चेदेव खलु गोः सकाशात् अस्माभिः पयः स्वीकर्तुं शक्यते तर्हि अग्निहोत्राङ्गं पयः पयसः कृते गोद्रव्यस्य विनियोगः जातः पयसः कृते गोद्रव्यस्य गोसकाशात् पयः स्वीकर्तव्यं नो चेत् अन्यप्राणिनः सकाशात् अपि पयः स्वीकर्तुं शक्यते तर्हि गौः इति द्रव्यं पयसः कृते विहितं गोः सकाशात् पयः स्वीकर्तुं वत्सस्य आलम्बनं क्रियते वत्सस्य आलम्बनं क्रियते चेत् गौः पयः ददाति नो चेत् न ददाति किल अतः वत्समालभेत इति वचनं किं बोधयति अग्निहोत्रार्थ पयसः कृते यत् गोदोहनं कर्तव्यं तादृशगोदोहनार्थं यदुपयुज्यते वत्सः तस्य आलम्बनं कर्तव्यम् इति विधानमस्ति वत्समालभेत इति पश्यतु दोहाङ्गत्वेन
साक्षात् विनियुक्तस्य श्रूयते वा गोद्रव्यस्य अत्र श्रूयते वा न लैव् मध्ये श्रूयते वा दृष्टं वा अस्तु साक्षात् विनियुक्तस्य गोद्रव्यस्य उपकारकः यः वत्सः तत्संस्कारकम् इदम् आलम्भनं क्लेशो नास्ति तृतीयः साक्षात् विनियुक्तस्य संस्कारः व्रीहीन् अवहन्ति इति उदाहरणेन निरूपितः साक्षात् विनियुक्तस्य श्रूयते किल साक्षात् विनियुक्तस्य यदुपकारकं तत्संस्कारः इत्यनेन वत्समालभेत इति उदाहरणेन तस्य विवरणं कृतं तृतीयः उपयोक्ष्यमाणसंस्कारः तृतीयो यथा तप्ते पयसि दध्यानयति इति अत्र सा वैश्वदेवी आमिक्षा इति वाक्येन तच्छब्देन निर्दिश्य वैश्वदेवयागाङ्गत्वेन विनियोक्ष्यमाणं यत् पयः तत्संस्कारकत्वात् विनियोक्ष्यमाणसंस्कारकं दध्यानयनं कः क्लेशः किमिति उच्यते चेत् मया अवगन्तुं शक्यते पश्यतु एकं वचनं वर्तते तप्ते पयसि दध्यानयति दध्यानयनं नाम किं दध्नः उपरि न दध्नः एवं क्षीरस्य उपरि स्थापनं तद् दध्यानयनम् इति उच्यते आनयनं नाम अन्यत्र प्रदेशात् स्वीकरणम् इति अत्र न तप्ते पयसि इति अत एव अधिकरणम् उक्तं तप्ते पयसि नाम अत्यन्तं तापः यस्मिन् पयसि वर्तते पयः नाम क्षीरं तस्मिन् क्षीरे दुग्धे दधि आनीयते चेत् दधिमिश्रणं क्रियते चेत् किं भवति क्षीरस्य नाशो जायते क्षीरस्य नाशः भवति किल किञ्चित् उष्णे पयसि दध्यानयनं क्रियते चेत् अग्रिमदिने दधि भवति तत् समग्रमपि क्षीरं दधि भवति किन्तु उष्णे क्षीरे न तप्ते पयसि उष्णे पयसि न तप्ते पयसि दध्यानयनं क्रियते चेत् किं भवति क्षीरस्य स्वरूपनाशः जायते कठिनभागः पृथक् भवति जलभागः पृथक् भवति इदम् अस्माभिः गृहादिषु द्रष्टुं शक्यते अत्यन्ततापः यस्मिन् सन्दर्भे वर्तते क्षीरे तदानीं दध्यानयनेन किं भवति क्षीरस्य स्वरूपं नश्यति तत्र कठिनभागस्य आमिक्षा इति नाम लोके पनीर् इति शब्देन तदेव वयं व्यवहरामः जलभागस्य वाजिनम् इति नाम वेदे आमिक्षा इति वाजिनम् इति च क्षीरस्य नाशदशायां कठिनभागस्य द्रवभागस्य च विभागः जायते किल तत्र कठिनभागस्य आमिक्षा इति नाम द्रवभागस्य वाजिनम् इति नाम इदानीम् आमिक्षा इति द्रव्यं यद् वर्तते तदुपयुज्य यागः क्रियते वैश्वदेवी आमिक्षा इति अस्ति तत्र चातुर्मास्ये आग्नेयम् अष्टाकपालं निर्वपति इत्यारभ्य सौम्यं चरुम् इति 8 प्रधानयागाः विहिताः तत्र वैश्वदेवीम् आमिक्षां द्यावापृथिव्यम् एककपालम् इति अस्ति किल तत्र वैश्वदेवी आमिक्षा इति वर्तते ततः तत्र यागप्रकरणे श्रौते वा वेदे एव अन्यत्र शाखायां वा न ज्ञायते तप्ते पयसि दध्यानयति इति वर्तते इदानीम् आमिक्षाद्रव्यस्य इतः परं विनियोगः न जातः पश्यतु वचनद्वयं तप्ते पयसि दध्यानयति सा वैश्वदेवी आमिक्षा सा वैश्वदेवी आमिक्षा इति वाक्येन यागः विधीयते इदं तर्हि चातुर्मास्यवाक्यं न अन्यस्मिन् प्रकरणे पुनः एतादृशं वाक्यं वर्तते सा वैश्वदेवी आमिक्षा इति तर्हि सा वैश्वदेवी आमिक्षा इति वाक्येनैव यागः विधीयते कुतः द्रव्यदेवतासम्बन्धः अत्रैव श्रूयते विश्वदेवदेवतासम्बन्धः आमिक्षा आख्यस्य द्रव्यस्य सम्बन्धश्च तर्हि विनियोगः इतः परम् अस्ति किन्तु संस्कारः पूर्वं यस्य विधानमेव नास्ति आमिक्षाद्रव्यस्य तस्य संस्कारः तु विहितः इतः परमेव विनियोगः विधानं सञ्जातम् इति अस्ति पश्यतु तृतीयः यथा तप्ते पयसि दध्यानयति इति अत्र सा नाम आमिक्षा वैश्वदेवी आमिक्षा इति वाक्येन तच्छब्देन सा इति तच्छब्दः वर्तते किल तच्छब्देन निर्दिश्य वैश्वदेवयागाङ्गत्वेन वैश्वदेवयागस्य अङ्गतया विनियोक्ष्यमाणं यत् पयः सा वैश्वदेवी इत्यत्रैव विनियोगः जायते ततः प्राक्
तप्ते पयसि इति वचनं वर्तते। यत् पयः तत्संस्कारकत्वात् विनियोक्ष्यमाणसंस्कारकं दध्यानयनं, विनियोक्ष्यमाणस्य कृते संस्कारः जायते इति दध्यानयनम्। अनन्तरम् इति त्रिविधम् उदाहरणं दत्तम्। अन्यानि कानिचन उदाहरणानि दीयन्ते। पशुपुरोडाशयागस्तु उपयोक्ष्यमाण संस्कारार्थः। पश्यतु, संस्कारः उपयुक्तः उपयोक्ष्यमाणः इति द्विविधः चिन्तितः किल। केचन संस्काराः उपयुक्तसंस्कारकाः अपि भवन्ति, उपयोक्ष्यमाणसंस्कारकाः अपि भवन्ति। केचन संस्काराः तथाविधाः। तत्र एकम् उदाहरणम् एतैः दत्तं। किमिति? पशुपुरोडाशयागः। तत्र वपया प्रातःसवने, पुरोडाशेन माध्यन्दिने, अङ्गैः तृतीयसवने इति सवनत्रयं, प्रातःसवनं, माध्यन्दिनसवनं, तृतीयसवनम् इति। तत्र पशुयागः वर्तते किल, सः मया पूर्वं ह्यः अपि इदम् उक्तमस्ति। पशोः सकाशात् विशसनं कृत्वा हृदयादि अङ्गानि अवद्य, हृदयाद्यङ्गानाम् अवदानं कृत्वा तेषामेव पाकं कृत्वा एवं खलु यागः प्रवर्तते। तत्र वपाख्यस्य अवयवस्य केवलं पाकः न क्रियते, तथैव आहुतिरूपेण दीयते। वपया प्रातःसवने एव, अनन्तरं माध्यन्दिने सवने पाकादिकं कृत्वा अनन्तरं पक्वस्य हृदयादि, तत्र हृदयस्य अग्रे वद्यति अथ जिह्वायाः इत्यादिकं वर्तते। तत्र हृदयाद्यवयवानां तृतीयसवने यागः भविष्यति। माध्यन्दिनसवने कश्चन पशुपुरोडाशयागः इति तस्य नाम। तत्र किं भवति, पशुयागे या देवता सा एव देवता पशुपुरोडाशयागस्यापि, सा एव देवता पशुपुरोडाशयागस्यापि। इदानीम् अनेन पशुपुरोडाशयागेन कः संस्कारः क्रियते इत्युक्तौ पशुयागीयदेवतायाः स्मारणं क्रियते। पशुयागे या देवता, तस्याः देवतायाः स्मारणं पशुपुरोडाशयागे भवति। याज्या पुरोनुवाक्या याज्या इत्यादिकं वर्तते किल, तत्र पशुयागीयदेवतायाः स्मारणं पशुपुरोडाशयागेन क्रियते इति स्थितिः। इदानीं पश्यतु, पशुयागः समाप्तः वा? न, आरब्धः किन्तु न समाप्तः, मध्ये पशुपुरोडाशयागः आगतः। तर्हि मध्ये आगन्तुकः अयं पशुपुरोडाशयागः पशुयागस्य अङ्गं, पशुयागस्य उपकारं करोति। केन प्रकारेण? पशुयागीयदेवता स्मारक नाम स्मरणमिति कश्चन संस्कारः पशुयागीयदेवतायां जायते पशुपुरोडाशयाग अनुष्ठानेन। अवगतं वा? तर्हि उपयुक्तः पशुयागे देवता उपयुक्ता कुतः? वपा इति यः अवयवः, तस्य अवयवस्य आहूतये देवतायाः उपयोगः जातः किल। अनन्तरम् इतः परं हृदयादि हविषु, हृदयादिरूप हविंषि यानि वर्तन्ते तेषां हविषां कृते अपि देवतायाः उपयोगः भविष्यति। तर्हि मध्ये क्रियमाण पशुपुरोडाशयागः तामेव देवताम् उपयुक्त इत्युक्ते प्रातःसवने वपायागरूपेण उपयुक्तस्य, एवं तृतीयसवने हृदयादि अङ्गयागे उपयोक्ष्यमाणस्य च देवतायाः उपयोक्ष्यमाणायाः देवतायाः संस्कारं जनयति इति कृत्वा पशुपुरोडाशयागः उपयोक्ष्यमाणदेवता संस्कारार्थः। त्यागांशे अदृष्टार्थः। तत्र यागे अंशद्वयं, देवतोद्देशः द्रव्यत्यागः इति खलु। तर्हि देवतोद्देशांशः एव देवतां स्मारयति, पशुयागीयदेवतां, पशुयागसम्बन्धिदेवतां स्मारयति। त्यागः अदृष्टार्थं क्रियते। तर्हि मध्याह्ने क्रियमाण पशुपुरोडाशयागीय यागगत उद्देशांशेन पशुयागीयदेवता स्मारणं संस्कारः, स च संस्कारः उपयुक्त उपयोक्ष्यमाण संस्कारः। अत्र तत्संस्कार्य अग्निशोमदेवतायाः, पश्यतु, अग्निशोमीयः पशुयागः, तत्संस्कार्य नाम संस्कारस्य, यस्य कृते संस्कारः सः संस्कार्यः,
तस्याः संस्कार्य अग्निशोमदेवतायाः वपायागे उपयुक्तार्थत्वात् मास्तु उपयुक्तत्वात् इति पर्याप्तं हृदयाद्यङ्गयागेषु उपयोक्ष्यमाणत्वाच्च इति। अनन्तरं स्विष्टकृद्यागः प्रधानयागसमाप्त्युत्तरं स्विष्टकृद्यागः भवति। सः स्विष्टकृद्यागः द्रव्यांशे देवतांशे च उपयुक्तसंस्कारार्थः त्यागांशे अदृष्टार्थश्च। अस्माकं स्मार्तकर्मसु कश्चन स्विष्टकृद्यागः भवति, सः यागः स्विष्टकृद्होमः, सः न दर्शपूर्णमासप्रकरणे अन्यः स्विष्टकृद्यागः भवति, सः अन्यः। कुतः इदं वदामि इत्युक्तौ प्रधानयागे उपयुक्तदेवतायाः पुनः उपयोगः वर्तते। अत्र तु स्विष्टकृत अग्निः एव देवता, अन्या देवता नास्ति सामान्यस्मार्थप्रयोगे। अयम् अन्यः यागः। पश्यतु, उपयोक्ष्यमाणदेवतासंस्कारार्थः अत्र स्विष्टकृद्यागः द्रव्यांशे, द्रव्यमपि प्रधानयागे यद्द्रव्यम् उपयुक्तं तस्यैव द्रव्यस्य शेषम् उपयुज्य स्विष्टकृद्यागः क्रियते। तर्हि द्रव्यांशे एकं, देवतांशे प्रधानयागे या देवता सा एव देवता स्विष्टकृद्यागस्यापि भवति इति देवतांशे च उपयुक्तसंस्कारार्थः स्विष्टकृद्यागः। त्यागांशे पुनः अदृष्टार्थः। अनन्तरं सूक्तवाकसाधनकं प्रहरणमपि तथैव। सूक्तवाकः इति भवति, इदन्द्या वा पृथिवी भद्रमभूत् इति आरभ्यते किल, तत्र प्रस्तरः इति उत्तरं बर्हिषः प्रस्तरगुं साधयति इति वर्तते। प्रस्तर नाम मुष्टिम् उपयुज्य एवम् आस्तरणं क्रियते। तत्र आस्तीर्णदर्भेषु पात्रसाधनं बहु कार्याणि क्रियन्ते। आस्तीर्णदर्भा वेदिमध्ये वेद्यां बर्हिंषि आसादयति इति वर्तते। वेद्यां बर्हिंषि आसाद्य तदुपरि पात्रसाधनादिकं कुर्वन्ति। यागः समाप्तश्चेत् इदानीं पात्रादिकं तु तत्र न भवति। वेद्याम् आस्तीर्णबर्हिषां प्रस्तरस्य, तस्यैव प्रस्तरः इति नाम, प्रस्तरस्य किं कर्तव्यम् इति न ज्ञायते। वेद्यां बर्हिंषि आस्तीर्य तस्यैव प्रस्तरः इति नाम, प्रस्तरस्य उपरि पात्रसाधनं कृतम्। अवगतं वा? यागाः सर्वेपि समाप्ताः। इदानीं वेद्यां प्रस्तरः केवलं तिष्ठति, तस्य किं कर्तव्यम् इति चिन्तायाम् अग्नौ प्रहरणं कर्तव्यम्। अग्नौ ज्वालनं क्रियते, तावदेव समाप्तं। तदर्थं किञ्चित् साधनं मन्त्रः वर्तते, स एव सूक्तवाकः अनुवाकः इति वर्तते। अग्निरिदगं हविरजुषत एवं रीत्या किमपि आगच्छति। अस्तु, तत्र तदेव सूक्तवाकसाधनकं प्रहरणमपि तथैव। सूक्तवाकनाम्ना यः अनुवाकः वर्तते तत् साधनं यस्य प्रहरणस्य, तत् प्रस्तरप्रहरणं, तदपि एवमेव उपयुक्तसंस्कारार्थः इति। अनन्तरम् उत्तमप्रयाजः नाम अन्तिमप्रयाजः, स्वाहाकारप्रयाजः इति नाम। समिधो यजति वसन्तमेवर्तु नाम वरुन्धे इत्यादि वाक्येन पञ्चप्रयाजाः विधीयन्ते। तत्र अन्तिमप्रयाजः किं? स्वाहाकारं यजति, स्वाहाकारप्रयाजः। स्वाहाकारप्रयाजस्य देवता नाम तस्मिन् प्रयोगे या देवता उपयुक्ता सर्वापि देवता स्वाहाकारप्रयाजस्य देवता भवति। तदेव अत्र उच्यते। उत्तमप्रयाजः यक्ष्यमाण प्रयाजः यागस्य पूर्वाङ्गं, प्रधानयागात् पूर्वं खलु प्रयाजः क्रियते इति कृत्वा इतः परमेव प्रधानयागाः भवन्ति। प्रधानयागेषु याः देवताः भवन्ति ताः देवताः अत्र उत्तमप्रयाजे आगच्छन्ति इति। यक्ष्यमाणदेवतासंस्कारत्वात् तदंशे उपयोक्ष्यमाणसंस्कारः, इतरांशे नाम त्यागांशे अदृष्टार्थः। अनन्तरं हृदयादि हविर्यागात् पूर्वं क्रियमाणः वसाहोमः अपि वसांशे प्रतिपत्तिः, इतरांशे अदृष्टार्थः इत्यादि ऊह्यम्। इदानीं तृतीयसवने हृदयादि अङ्गयागः भवति इति उक्तं किल।
हृदयादि हविर्यागात् पूर्वम् एकः होमः आगच्छति, वसाहोमः इति तस्य नाम। नाम यस्मिन् जले हृदयादि अवयवानां पाकः जातः तस्य जलस्य उपयोगेन कश्चन होमः विहितः। अवगतं वा? सः होमः वसाहोमः इति उच्यते। वसाहोमः अपि वसांशे प्रतिपत्तिः, नाम उपयोगः जातः, पाके खलु तज्जलम् उपयुक्तं, तर्हि वसांशे प्रतिपत्तिः, इतरांशे अदृष्टार्थः इत्यादि ऊह्यम्। एवं रीत्या दृष्टप्रयोजनम् अयं सारः। दृष्टप्रयोजनं यत्र यत्र वक्तुं शक्यते तत्र दृष्टप्रयोजनम् उच्यते इति। केचित्तु इदानीं प्रतिपत्तिप्रकरणं समाप्यते। केचन प्रतिपत्तिलक्षणम् अन्यादृशं वदन्ति। किमिति? उपयोक्ष्यमाणसंस्कारभिन्नसंस्कारकर्मत्वं प्रतिपत्तिकर्मत्वम् इति वदन्ति। कथं? चतुरवत्तद्रव्यस्य होमेन भस्मीभूतस्य होमे उपयोक्ष्यमाणत्वाभावात् तद्भिन्नत्वं होमे अस्ति इति लक्षणसङ्गतिः इत्याहुः। अत्र उपयुक्तस्य आकीर्णकरता निवर्तकं कर्म प्रतिपत्तिकर्म इति लक्षणम् उक्तम् आदौ। प्रतिपत्तिकर्मणः किं लक्षणम्? उपयुक्तस्य आकीर्णकरता निवर्तकं प्रतिपत्तिः इति आरब्धं। केषाञ्चित् मतम् अन्यादृशं, तस्मिन् मते अन्यद् लक्षणम् उक्तं, तस्य खण्डनादिकं न कृतम्, अङ्गीकृतम्। उपयोक्ष्यमाणसंस्कार भिन्नसंस्कारकर्मत्वं प्रतिपत्तिकर्मत्वम् इति। तत् उपयोगसमानकाले अस्ति चेद्वा भवतु, उपयोगानन्तरं वा भवतु इति। अत्र अयं विशेषः। इतः परम् अन्यदेव प्रकरणम् आरभ्यते। अर्थकर्मणि द्रव्यापेक्षया कर्मणः प्राधान्यं, कर्मणि द्रव्यस्य गुणत्वं। गुणकर्म विविधम्। अर्थकर्म संस्कारः अर्थकर्म गुणकर्म इति कर्म द्विविधं। सामान्यतः कर्म द्विविधम्, अर्थकर्म गुणकर्म चेति इति आरब्धं। तत्र अर्थकर्म गुणकर्मणोर्मध्ये कः विशेषः इति अत्र उच्यते। अर्थकर्मणि द्रव्यापेक्षया कर्मणः प्राधान्यं। पश्यतु, अग्निहोत्रहोमः अर्थकर्म। तस्मिन् अग्निहोत्रे द्रव्यं भवति दध्यादिकं। तर्हि होमः प्रधानं, दधि अङ्गम्। एवमस्ति चेत् अर्थकर्म इति उच्यते। कर्म प्रधानं, द्रव्यम् अङ्गम् इति चेत् अर्थकर्म। द्रव्यं प्रधानं, कर्म द्रव्यस्य अङ्गम् इति चेत् तद् गुणकर्म इति उच्यते। यथा आद्यस्य उदाहरणम्, अर्थकर्मणः उदाहरणं पश्यतु। अग्निहोत्रादौ दध्यादेर्गुणत्वं। द्वितीयं, गुणकर्मणि द्रव्यस्य प्राधान्यं, द्रव्ये च कर्मणः गुणत्वं। कथं? व्रीहीन् प्रोक्षति। अत्र प्रोक्षणं कर्म, प्रोक्षणाख्यं कर्म किमुद्देशेन विधीयते? व्रीह्युद्देशेन। तर्हि व्रीहिः प्रधानं, प्रोक्षणम् अङ्गम्। एवम् अवहन्ति, व्रीहीन् अवहन्ति इति अस्ति। अवहननं व्रीह्यर्थं क्रियते। तर्हि व्रीहिः द्रव्यं प्रधानं, कर्म द्रव्यस्य अङ्गम् इति। व्रीहीन् प्रोक्षति अवहन्ति इत्यादौ द्वितीयया व्रीहीणां क्रिया साध्यत्वप्रतीतेः। पश्यतु, द्वितीय यदुक्तं तत् प्रधानं। अवहनक्रियया व्रीहिः साध्यं भवति। क्रियापेक्षया द्रव्यस्य प्राधान्यं, प्रोक्षणादिक्रियायाः तदपेक्षया गुणत्वं। प्रोक्षणक्रिया तदपेक्षया नाम व्रीह्यपेक्षया अङ्गं भवति। पुनरपि गुणकर्म चतुर्विधम्। उत्पत्ति आप्ति विकृति संस्कृति भेदात् इति गुणकर्मणः चातुर्विध्यम् उच्यते। तद् श्वः पठामः। सूर्यनारायणं वन्दे।